अथ श्रीललितासहस्रनामस्तोत्र फलश्रुतिः। इत्येतन्नाम साहस्रं कथितं ते घटोद्भवा रहस्यानां रहस्यं च ललिता प्रीतिदायकं सर्वापमृत्युशमनं कालमृत्युनिवारणं सर्वज्वरात्तिशमनं दीर्घायुष्यप्रदायकम् अनेन सदृशं स्तोत्रं न भूतं न भविष्यति सर्वरोगप्रशमनं सर्वसम्पत्प्रवर्धनं पुत्रप्रथमपुत्राणां पुरुषार्थप्रदायकम् इदं विशेषात् श्रीदेव्याः स्तोत्रं प्रीतिविधायकं जपे नित्यं प्रयत्नेन ललितोपास्ति तत्परः प्रातः स्नात्वा विधानेन सन्ध्याकर्म समाप्य च पूजागृहं ततो गत्वा चक्रराजं समर्चयेत् विद्यां जपेत् सहस्रं वा त्रिशतं शतमेव वा रहस्यनाम साहस्रम् इदं पश्चात् पठेन्नरः जन्ममध्ये सकृच्छापि ययेतत्पठते सुधीः तस्य पुण्यफलं वक्ष्ये शृणुत्वं कुम्भसम्भवा गङ्गादिसर्वतीर्थेषु यस्नायात् कोटिजन्मसु कोटिलिङ्गप्रतिष्ठां च यः कुर्यादविमुक्तके कुरुक्षेत्रे तु यो दद्यात् कोटिवारं रविग्रहे कोटिः सुवर्णभाराणां श्रोत्रियेषु द्विजन्मसु यः कोटिं हयमेधानाम् आहरेद्गाङ्गरोधसि आचरेत्कूपकोटिर्यो निर्जले मरुभूतले दुर्भिक्षे यः प्रतिदिनं कोटिब्राह्मणभोजनं श्रद्धया परया कुर्यात् सहस्रं परिवत्सरान् तत्पुण्यं कोटिगुणितं भवेत् पुण्यमनुत्तमम् रहस्यनाम साहस्रे नाम्नोऽप्येकस्य कीर्तनात् रहस्यनाम साहस्रे नामैकमपि यः पठेत् तस्य पापानि नश्यन्ति महान्त्यपि न संशयः नित्यकर्मानुष्ठानात् निषिद्धकरणादपि यत्पापं जायते पुंसां तत्सर्वं नश्यति ध्रुवम् बहुनात्र किमुक्तेन शृणुत्वं कुम्भसम्भवा अत्रैकनाम्नो या शक्तिः पातकानां निवर्तने तन्निवर्त्यमघं कर्तुं नालं लोकाश्चतुर्दश यश्चक्वानाम साहस्रं पापहानिमभीप्सति स हि शीतनिवृत्त्यर्थं हिमशैलं निषेवते भक्तो यः कीर्तये नित्यम् इदं नाम सहस्रकम् तस्मै श्रीललितादेवी प्रीताभीष्टं प्रयच्छति अकीर्तयन्निदं स्तोत्रं कथं भक्तो भविष्यति नित्यं संकीर्तनासक्तः कीर्तयेत् पुण्यवासरे संक्रान्तौ विषुवे चैव स्वजन्मत्रितये जने नवम्यां वा चतुर्दश्यां सितायां शुक्रवासरे कीर्तयेन्नाम साहस्रं पौर्णमास्यां विशेषतः पौर्णमास्यां चन्द्रबिम्बे ध्यात्वा श्रीललिताम्बिकां पञ्चोपचारैः सम्पूज्य पठेन्नाम सहस्रकम् सर्वे रोगाः प्रणश्यन्ति दीर्घायुष्यं च विन्दति अयम् आयुष्करो नाम प्रयोगः कल्पचोदितः ज्वरार्तिं शिरसिं स्पृष्ट्वा पठेन्नाम सहस्रकम् तत्क्षणात् प्रशमं याति शिरस्तोदो ज्वरोऽपि च सर्वं व्याधिनिवृत्त्यर्थं स्पृष्ट्वा भस्मजपेदिदम् तद्भस्मधारणादेव नश्यन्ति व्याधयः क्षणात् जलं सम्मन्त्र्य कुम्भस्थं नाम साहस्रतो मुने अभिषिञ्चेद्ग्रहग्रस्तान् ग्रहा नश्यन्ति तत्क्षणात् सुधासागरमध्यस्थां ध्यात्वा श्रीललिताम्बिकां यः पठेन्नाम साहस्रं विषं तस्य विनश्यति वन्ध्यानां पुत्रलाभाय नाम साहस्रमन्त्रितं नवनीतं प्रदद्यात्तु पुत्रलाभं भवेद्ध्रुवम् देव्याः पाशेन सम्बद्धाम् आकृष्टामङ्कुशेन च ध्यात्वा भीष्टां स्त्रियं रात्रौ जपेन्नाम सहस्रकम् आयाति स्वसमीपं सा यद्यप्यन्तः पुरं गता
राजाकर्षणकामश्चेत् राजा वसथदिङ्मुखः त्रिरात्रं यः पठेदेतत् श्रीदेवी ध्यानतत्परः स राजा पारवस्येन तुरङ्गं वा मतङ्गजम् आरुह्यायाति निकटं दासवत्प्रणिपत्य च तस्मै राज्यं च कोशं च ददात्येव वशङ्गतः रहस्यनाम साहस्रं यः कीर्तयति नित्यशः तन्मुखालोकमात्रेण मुह्येल्लोकत्रयं मुने यस्त्विदं नाम साहस्रं सकृत्पठति भक्तिमान् तस्य ये शत्रवस्तेषां निहन्ति शरभेश्वरः यो वाभिचारं कुरुते नाम साहस्रपाठके निर्वर्त्य तत्क्रियां हन्यात् तं वै प्रत्यङ्गिरा स्वयं ये क्रूरदृष्ट्या वीक्षन्ते नाम साहस्रपाठकम् तानन्धान् कुरुते क्षिप्रं स्वयं मार्ताण्डभैरवः धनं यो हरते चोरो नाम साहस्रजापिनः यत्र यत्र स्थितं वापि क्षेत्रपालो निहन्ति तं विद्यासु कुरुते वादं यो विद्वान्नाम जापिना तस्य वाक्स्तम्भनं सद्यः करोति न कुलेश्वरी यो राजा कुरुते वैरं नाम साहस्रजापिना चतुरङ्गबलं तस्य दण्डिनी संहरेत् स्वयं यः पठेन्नाम साहस्रं षण्मासं भक्तिसंयुतः लक्ष्मीचाञ्चल्यरहिता सदा तिष्ठति तद्गृहे मासमेकं प्रतिदिनं त्रिवारं यः पठेन्नरः भारती तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः यस्त्वेकवारं पठति पक्षमाक्रमतन्द्रितः मुह्यन्ति कामवशगाः मृगाक्षस्तस्य वीक्षणात् यः पठेन्नाम साहस्रं जन्म मध्ये शतुर्नरः तद्दृष्टिगोचरात् सर्वे मुच्यन्ति सर्वकिल्बिषैः यो वेत्ति नाम साहस्रं तस्मै देयं द्विजन्मने अन्नं वस्त्रं धनं धान्यं नान्येभ्यस्तु कदाचन श्रीमन्त्रराजं यो वेत्ति श्रीचक्रं यः समर्चति यः कीर्तयति नामानि तं सत्पात्रं विदुर्बुधाः तस्मै देयं प्रयत्नेन श्रीदेवी प्रियमिच्छता न कीर्तयति नामानि मन्त्रराजं न वेत्ति यः वसुतुल्यः स विज्ञेयः तस्मै दत्तं निरर्थकं परीक्ष्य विद्या विदुषः तेभ्यो दद्याद्विचक्षणः श्रीमन्त्रराजसदृशो यथा मन्त्रो न विद्यते देवताललितातुल्या यथा नास्ति घटोद्भवा रहस्यनाम साहस्रतुल्या नास्ति तथा स्तुतिः लिखित्वा पुस्तके यस्तु नाम साहस्रमुत्तमं समर्चयेत् सदा भक्त्या तस्य तुष्यति सुन्दरी बहुनाकृतिमुक्तेन शृणुत्वं कुम्भसम्भवा नानेन सदृशं स्तोत्रं सर्वतन्त्रेषु विद्यते तस्मादुपासको नित्यं कीर्तयेदिदमादरात् येभिर्नाम सहस्रैस्तु श्रीचक्रं योच्चयेत् सकृत् पद्मैर्वा तुलसीपत्रैः कल्हारैर्वा कदम्बकैः चम्पकैर्जातिकुसुमैः मल्लिकाकरवीरकैः उत्पलैर्बिल्वपत्रैर्वा कुन्दकेसरपाटलैः अन्यैः सुगन्धिकुसुमैः केतकीमाधवीमुखैः तस्य पुण्यफलं वक्तुं न शक्नोति महेश्वरः सा वेत्ति ललिता देवी स्वचक्रार्चनजं फलम् अन्ये कथं विजानीयुः ब्रह्माद्या स्वल्पमेधसः प्रतिमासं पौर्णमास्यां येभिर्नाम सहस्रकैः रात्रौ यश्चक्रराजस्थाम् अर्चयेत् परदेवतां स एव ललितारूपः तद्रूपा ललिता स्वयं न तयोर्विद्यते भेदो भेदकृत्पापकृद्भवेत् महानवम्यां यो भक्तः श्रीदेवीं चक्रमध्यगाम् अर्चयेन्नाम साहस्रैः तस्य मुक्तिः करे स्थिता यस्तु नाम सहस्रेण
शुक्रवारे समर्चयेत्। चक्रराजे महादेवीं तस्य पुण्यफलं शृणु। सर्वान् कामानवाप्नोति सर्वसौभाग्यसंयुतः। पुत्रपौत्रादिसंयुक्तो भुक्त्वा भोगान्यधेप्सितान्। अन्ते श्रीललितादेव्याः सायुज्यमतिदुर्लभम्। प्रार्थनीयं शिवाद्यैश्च प्राप्नोत्येव न संशयः। यः सहस्रं ब्राह्मणानां येभिर्नामसहस्रकैः समत्यभोजयेद्भक्त्या पायसापूपषड्रसैः। तस्मै प्रीणाति ललिता स्वसाम्राज्यं प्रयच्छति। न तस्य दुर्लभं वस्तु त्रिषु लोकेषु विद्यते। निष्कामः कीर्तयेद्यस्तु नाम साहस्रमुत्तमम्। ब्रह्मज्ञानमवाप्नोति येन मुच्येत बन्धनात्। धनार्थी धनमाप्नोति यशोर्थी चाप्नुयाद्यशः। विद्यार्थी चाप्नुयाद्विद्यां नाम साहस्रकीर्तनात्। नालेन सदृशं स्तोत्रं भोगमोक्षप्रदं मुने। कीर्तनीयमिदं तस्मात् भोगमोक्षार्थिभिर्नरैः। चतुराश्रमनिष्ठैश्च कीर्तनीयमिदं सदा। स्वधर्मसमनुष्ठान वैकल्यपरिपूर्तये। कलौ पापैकबहुले धर्मानुष्ठानवर्जिते। नाम संकीर्तनं मुक्त्वा नृणां नान्यत्परायणम्। लौकिकाद्वचनान्मुख्यं विष्णुनामानुकीर्तनम्। विष्णुनामसहस्राच्च शिवनामैकमुत्तमम्। शिवनामसहस्राच्च देव्या नामैकमुत्तमम्। देवी नामसहस्राणि कोटिशः सन्ति कुम्भजा। तेषु मुख्यं दशविधं नाम साहस्रमुच्यते। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। गंगा भवानी गायत्री काली लक्ष्मी सरस्वती राजराजेश्वरी बाला श्यामला ललिता दश। रहस्यनाम साहस्रं मुख्यं दशश्रुतेष्वपि। तस्मात् संकीर्तये नित्यं कलिदोषनिवृत्तये। मुख्यं श्रीमातृनामेति न जानन्ति विमोहिताः। विष्णुनामपराः केचित् शिवनामपराः परे। न कश्चिदपि लोकेषु ललितानाम तत्परः। येनान्यदेवतानाम कीर्तितं जन्मकोटिषु। तस्यैव भवति श्रद्धा श्रीदेवी नाम कीर्तने। चरमे जन्मनि यथा श्रीविद्योपासको भवेत्। नाम साहस्रपाठश्च तथा चरमजन्मनि। यथैव विरला लोके श्रीविद्याचारवेदिनः तथैव विरला लोके नाम साहस्रपाठकाः। मन्त्रराजजपं चैव चक्रराजार्चनं तथा। रहस्यनामपाठश्च नाल्पस्य तपसः फलम्। अपठन्नाम साहस्रं प्रीणयेद्यो महेश्वरीं। स चक्षुषा विना रूपं पश्येदेव विमूढधीः। रहस्यनाम साहस्रं चक्त्वा यस्सिद्धिकामुकः स भोजनं विना नूनं क्षुन्निवृत्तिमभीप्सति। यो भक्तो ललितादेव्याः स नित्यं कीर्तयेदिदं। नान्यथा प्रीयते देवी कल्पकोटिशतैरपि। तस्मात् रहस्यनामानि श्रीमातुः प्रयतः पठेत्। इति ते कथितं स्तोत्रं रहस्यं कुम्भसम्भवा। नाविद्यावेदिने ब्रूयात् नाभक्ताय कदाचन। यथैव गोप्या श्रीविद्या तथा गोप्यमिदं मुने। पशुतुल्येषु न ब्रूयात् जनेषु स्तोत्रमुत्तमम्। यो ददाति विमूढात्मा श्रीविद्यारहिताय च। तस्मै कुप्यन्ति योगिन्यो सोऽनर्थं सुमहान् स्मृतः। रहस्यनाम साहस्रं तस्मात् सङ्गोपयेदिदं। स्वातन्त्र्येण मया नोक्तं तवापि कलशोद्भवा। ललिता प्रेरणेनैव
मयोक्तं स्तोत्रमुत्तमम् कीर्तनीयमिदं भक्त्या कुम्भयोने निरन्तरम् तेन तुष्टा महादेवी तवाभीष्टं प्रदास्यति इत्युक्त्वा श्रीहयग्रीवः ध्यात्वा श्रीललिताम्बिकाम् आनन्दमग्नहृदयः सद्यः पुलकितो भवतु इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीव अगस्त्य संवादे श्रीललितारहस्यनाम साहस्रफलनिरूपणं नाम तृतीयोऽध्यायः समाप्तः। ॐ तत्सत्।